चन्द्रशेखरभारती विवेकिनं महाप्रज्ञं धैर्योदारयक्षमानिधिं सदाभिनवपूर्वन्तं विद्यातीर्थगुरुं भजे अज्ञानां जाह्नवीतीर्थं विद्यातीर्थं विवेकिनां सर्वेषां सुखदं तीर्थं भारतीतीर्थमाश्रये विद्याविनयसम्पन्नं वीतरागं विवेकिनं वन्दे वेदान्ततत्त्वज्ञं विदुषेखरभारतीं न कर्मणां त्वजयातनेन त्यागेन तत्त्वमानसुः परेण नागं निहितं गुहायां विभ्राजते तद्यतयो विशन्ति वेदान्तविज्ञानसुनिश्चितार्थाः सन्न्यासयोगा यतयशुद्धसत्त्वाः ते ब्रह्मलोके परान्तकाले परामृताः परिमुच्यन्ते सर्वे चक्रं विभावं परमेष्णुभूतं यत्पुण्डरे पुरमभ्यसत्यस्थम् तत्रापि लक्ष्यं गगनं विशोकस्तस्मिन्निरन्तस्तविभासयोग्यं यो वेदायोत्तरः प्रोक्तो वेदान्तेन तस्य प्रकृतिलीनस्य यत्परस्य महेश्वरः श्रीमत्परमहंसकविराजकाचार्यवर्या पदवाक्यक्रमाणमाणानां यमनियमासनप्राणायामसत्याहारधारणाध्यानसमाधिनं महाप्रज्ञं धैर्योदार्यक्षमानिधिं सदाभिनवपूर्वन्तं विद्यातीर्थगुरुं भजे ज्ञानां जाह्नवीतीर्थं विद्यातीर्थं विवेकिनां सर्वेषां सुखदं तीर्थं भारतीतीर्थमाश्रये विद्याविनयसम्पन्नं वीतरागं विवेकिनं वन्दे वेदान्ततत्त्वज्ञं विदुषेखरभारतीम् ॐ यो वेदान्तोत्तरप्रोक्तो वेदान्तेन प्रतिष्ठितः तस्य प्रकृतिरीनस्य यत्परस्य विश्वरूपा जागरिणी स्वपन्थी दैत्यसात्विका सुखदा प्राज्ञात्मिका तुर्या सर्वावस्था विवर्जिता सृष्टिकर्ते ब्रह्मरूपा गोप्त्री गोविन्दरूपिणी संहारिणी रुद्ररूपा तिरोधानकरीश्वरी सदा अस्माकं सर्वेषां सकुटुम्बानां लोकानां च सर्वेषां प्राणिनां यथाशक्ति सकलविध श्रेयः कल्याण परम्परा प्राप्त्यर्थं व्यासबोधित ज्ञानबोधारं व्यासं यथाशक्ति पूजयामः। भगवान की व्यास भगवान की वस्त्रतांबूलं तुभ्यमहं संप्रदते नमः। सद्गुरुनाथ भगवान की गुरवे सर्वलोकानां भिषजे भवरोगिणां धये सर्वविद्यानां दक्षिणामूर्तये नमः। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः।
గురువు గారిని పూజించుకునే అవకాశం అందరికీ ఉంటుంది. హారతి అయిన తర్వాత బయటికి వస్తాం. వ్యాసుల వారికి ఆలస్యం ఉంటుంది. లోపలికి వ్యాసుని తీసుకెళ్ళి హారతి తీసుకున్న తర్వాత అందరికీ అవకాశం ఉంటుంది.